इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। ह्यः सायं नवदिल्लीस्थ ऐतिहासिक विजय चौक इत्येतस्मिन् स्थले बीटिंग द रिट्रीट इत्येतत् गणतंत्र समापन परः कार्यक्रमः समायोजितः। प्रधानमंत्री नरेन्द्र मोदी अद्य प्रातः 11:30 आकाशवाणीतः स्वीय मन की बात इति कार्यक्रमे देशवासिभिः साकं विचार विनिमयं करिष्यति। अपि च स्वास्थ्य मन्त्रालयेनोक्तं यत् राष्ट्रव्यापी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 60,65,6 कोट्यधिकानि कोरोना रोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। प्रियाः श्रोतारः, कोरोना महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथवार्ताः विस्तरेण। बीटिंग द रिट्रीट इत्येतत् गणतंत्र समापन परः कार्यक्रमः ह्यः सायं नवदिल्लीस्थ ऐतिहासिक विजय चौक इत्येतस्मिन् स्थले समायोजितः। अस्मिन् आयोजने मुख्याकर्षकाणि आसन् प्रथमवारं सम्मिलितानि आकाशे भव्यतां प्रसारण पराणि 1,000 संख्याकानि ड्रोनयन्त्राणि। स्वतंत्रतायाः अमृत महोत्सवस्य उपलक्ष्ये प्रथमवारं ड्रोन प्रदर्शनी अस्मिन् समारोहे सम्मिलिता आसीत्। इयं ड्रोन प्रदर्शनी स्टार्टअप बोट लैब डायनेमिक्स इत्येतेन दिल्लीस्थ भारतीय प्रौद्योगिकी संस्थानस्य अथ च विज्ञान प्रौद्योगिकी विभागस्य सहयोगेन कृता आसीत्। ड्रोन प्रदर्शन्यावधौ नैकानि गीतानि वादितानि। स्वतंत्रतायाः अमृत महोत्सवम् आमानयितुं समारोहे नैकानि वाद्य यंत्र गीतानि श्रुतानि। येषु हिन्द की सेना, ए मेरे वतन के लोगों इत्येतानि सम्मिलितानि आसन्। राष्ट्रपतिः रामनाथ कोविन्दः, प्रधानमंत्री नरेन्द्र मोदी, रक्षामंत्री राजनाथ सिंहः, सैन्यत्रयस्य प्रमुखाश्च अस्मिन् समारोहे उपस्थिताः आसन्। अस्य कार्यक्रमस्य समापनं सारे जहां से अच्छा इत्येतस्य लोकप्रिय गीतेन साकम् अभवत्। अवधेयास्पदमस्ति यत् बीटिंग द रिट्रीट इत्येतत् कार्यक्रमः एका प्राचीन परम्परा विद्यते, यद्धि तत्कालं स्मारयति यदा सैनिकाः सूर्यास्त समये युद्धभूमिं त्यक्त्वा स्वीय सैन्य शिविरेषु गच्छन्ति स्म। प्रधानमंत्री नरेन्द्र मोदी अद्य आकाशवाणीतः स्वीय मन की बात इति कार्यक्रमे देशवासिभिः साकं विचार विनिमयं करिष्यति। अद्य राष्ट्रपितुः महात्म गांधिनः पुण्यतिथ्यवसरे प्रातः 11:00 प्रधानमंत्री तस्मै श्रद्धांजलिं समर्पयिष्यति। अस्मात् कारणात् मन की बात इति मासिक कार्यक्रमस्य प्रसारणं प्रातः 11:30 भविष्यति। अस्य कार्यक्रमस्य इदं 85तमं संस्करणं भविता। अस्य कार्यक्रमस्य प्रसारणं आकाशवाण्या दूरदर्शनस्य च सर्वाभिः वाहिनीभिः प्रसारयिष्यते। अपि च आकाशवाण्याः वेबफलके www.newsonair इत्यत्रापि द्रष्टुं शक्यते। अयं कार्यक्रमः आकाशवाणी, दूरदर्शनम्, प्रधानमंत्री कार्यालयः, सूचना प्रसारण मन्त्रालयः इत्येतेषां यूट्यूब वाहिनीष्वपि द्रष्टुं शक्यते। स्वास्थ्य मन्त्रालयेनोक्तं यत् राष्ट्रव्यापी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 60,65,6 कोट्यधिकानि कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। ह्यः 53,00,000 इमानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वस्थतामितिः 93.89% मिता सञ्जाता। इति वार्ताः।